नमोऽस्तु देवि वाराहि जयैकारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवति प्रिये। जय क्रोडास्तु वाराहि देवी त्वं च नमाम्यहम्। जय वाराहि विश्वेशि मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिनि ते नमः। रुन्दे रुन्दिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाहो स्तम्भकरी वन्दे त्वां जिह्वास्तम्भकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरुते योग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके षड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननास्तोत्रं सर्वपापविनाशनं। पठेद्या सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः। महादायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवाराही स्तोत्रं सम्पूर्णम्।